Govinda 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 Govinda. श्रीगुरुभ्यो नमः। हरिः ॐ। परिभूरग्निं परिभूरिति परिभूः, अग्निं परिभूः, परिभूरिन्द्रम्, परिभूरिति परिभूः, इन्द्रं परिभूः, परिभूर्विश्वान्, परिभूरिति परिभूः, विश्वान् देवान्, देवान् परिभूः, परिभूर्माम्, परिभूरिति परिभूः, मागुं सह, सह ब्रह्मवर्चसेन, ब्रह्मवर्चसेन सह, ब्रह्मवर्चसेनेति ब्रह्म वर्चसेन स नः, नो पवस्व, पवस्व शं, शं गवे, गवे शं, शं जनाय, जनाय शं, शमर्वते, अर्वते शं, शगुं राजन्, राजन्नोषधीभ्यः, ओषधीभ्योऽच्छिन्नस्य, ओषधीभ्य इत्योषधीभ्यः अच्छिन्नस्य ते, ते रयिपते, रयिपते सुवीर्यस्य, रयिपत इति रयीपते, सुवीर्यस्य रायः, सुवीर्यस्येति सुवीर्यस्य रायस्पोषस्य, पोषस्य दधितारः, दधितारस्याम, स्यामेति स्याम, तस्य मे, मे रास्व, रास्व तस्य, तस्य ते, ते भक्षीय, भक्षीय तस्य, तस्य ते, त इदम्, इदमुत्, उन्मृजे, मृज इति मृजे, प्राणाय मे, प्राणायेति प्राणाय मे वर्चोदाः, वर्चोदा वर्चसे, वर्चोदा इति वर्चः दाः, वर्चसे पवस्व, पवस्व तस्य, तस्य अपानाय, अपानाय व्यानाय, अपानायेत्यपानाय व्यानाय वाचे, व्यानायेति वी अनाय वाचे दक्षक्रतुभ्याम्, दक्षक्रतुभ्याम् चक्षुर्भ्याम्, दक्षक्रतुभ्यामिति दक्षक्रतुभ्याम् चक्षुर्भ्याम् मे, चक्षुर्भ्यामिति चक्षुभ्याम् मे वर्चोदौ, वर्चोदौ वर्चसे, वर्चोदाविति वर्चः दौ वर्चसे पवेथाम्, पवेथागुश्रोत्राय, श्रोत्रायात्मने, आत्मनेऽङ्गेभ्यः, अङ्गेभ्य आयुषे, आयुषे वीर्याय, वीर्याय विष्णोः, विष्णोरिन्द्रस्य, इन्द्रस्य विश्वेषाम्, विश्वेषाम् देवानाम्, देवानाम् जठरम्, जठरमसि, असि वर्चोदाः, वर्चोदा मे, वर्चोदा इति वर्चः दाः मे वर्चसे, वर्चसे पवस्व, पवस्व तस्य कोऽसि, असि कः, को नाम, नाम कस्मै, कस्मै त्वा, त्वा काय, कायत्वा, त्वायम्, यन्त्वा, त्वा सोमेन, सोमेनातिष्ठामि। अतितृपम् अतितृपं यं त्वा त्वा सोमेन सोमेनामीमदम् अमीमदगुं सुप्रजाः सुप्रजाः प्रजया सुप्रजा इति सुप्रजाः प्रजया भूयासम् प्रजयेति प्रजया भूयासगुं सुवीरः सुवीरो वीरैः सुवीर इति सुवीरः वीरैः सुवर्चाः सुवर्चा वर्चसा सुवर्चा इति सुवर्चाः वर्चसा सुपोषः सुपोषः पोषैः सुपोष इति सुपोषः पोषैर्विश्वेभ्यः विश्वेभ्यो मे रूपेभ्यः रूपेभ्यो वर्चोदाः वर्चोदा वर्चसे वर्चोदा इति वर्चः दाः वर्चसे पवस्व पवस्व तस्य तस्य मे रास्व रास्व तस्य तस्य ते भक्षीय भक्षीय तस्य तस्य ते त इदम् इदमुत् उन्मृजे मृज इति मृजे बुभूषन्नव अवेक्षेत ईक्षेतैषः एष वै पात्रियः पात्रियः प्रजापतिः प्रजापतिर्यज्ञः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिः प्रजापतिस्तम् प्रजापतिरिति प्रजापतिः तमेव एव तर्पयति तर्पयति सः स एनम् एनम् तृप्तः तृप्तो भूत्या भूत्याभि अभिपवते पवते ब्रह्मवर्चसकामः ब्रह्मवर्चसकामो वा ब्रह्मवर्चसकाम इति ब्रह्मवर्चसा कामः अवेक्षेत ईक्षेतैषः एष वै पात्रियः पात्रियः प्रजापतिः प्रजापतिर्यज्ञः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिः प्रजापतिस्तम् प्रजापतिरिति प्रजापतिः तमेव एव तर्पयति तर्पयति सः स एनम् तृप्तः तृप्तो ब्रह्मवर्चसेन ब्रह्मवर्चसेनाभि ब्रह्मवर्चसेनेति ब्रह्म वर्चसेन अभिपवते पवत आमयावी आमयाव्यव अवेक्षेत ईक्षेतैषः एष वै पात्रियः पात्रियः प्रजापतिः प्रजापतिर्यज्ञः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिः प्रजापतिस्तम् प्रजापतिरिति प्रजापतिः तमेव एव तर्पयति तर्पयति सः स एनम् एनम् तृप्तः तृप्त आयुषा आयुषाभि अभिपवते पवतेऽभिचरन् अभिचरन्नव अभिचरन्नित्यभिचरन् अवेक्षेत ईक्षेतैषः एष वै पात्रियः पात्रियः प्रजापतिः प्रजापतिर्यज्ञः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिः प्रजापतिस्तम् प्रजापतिरिति प्रजापतिः तमेव एव तर्पयति तर्पयति सः स एनम्। एनं तृप्तः प्राणापानाभ्यां वाचः प्राणापानाभ्यामिति प्राण अपानाभ्यां वाचो दक्षक्रतुभ्यां चक्षुर्भ्यां दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यां श्रोत्राभ्यां चक्षुर्भ्यामिति चक्षुभ्यां श्रोत्राभ्यामात्मनः आत्मनोऽङ्गेभ्यः अङ्गेभ्य आयुषः आयुषोऽन्तः अन्तरेति एति ताजक् प्रधन्वति धन्वतीति धन्वति स्वस्तिः स्वस्तिर्विघनः विघनः स्वस्तिः विघन इति विघनः स्वस्तिः परशुः परशुर्वेदिः वेदिः परशुः परशुर्नः न स्वस्तिः स्वस्तिरिति स्वस्तिः यज्ञया यज्ञकृतः यज्ञकृतस्थ यज्ञकृत इति यज्ञकृतः स्थते ते मास्मिन् अस्मिन् यज्ञे यज्ञ उपह्वयध्वम् ह्वयध्वमुप उपमा द्यावा पृथिवी ह्वयेताम् द्यावा पृथिवी इति द्यावा पृथिवी ह्वयेतामुप उपास्तावः आस्तावः कलशः आस्ताव इत्यास्तावः कलशः सोमः सोमो अग्निः अग्निरुप उपदेवाः देवा उपयज्ञः यज्ञ उपमा होत्राः होत्रा उपहवे ह्वयन्ताम् उपहव इत्युपहवे ह्वयन्तान्नमः नमोऽग्नये अग्नये मखघ्ने मखस्य मखघ्न इति मखघ्ने मखस्य मा यशः यशोर्यात् अर्यादिति इत्याहवनीयम् आहवनीयमुप आहवनीयमित्याहवनीयम् उपतिष्ठते तिष्ठते यज्ञः यज्ञो वै मखः मखो यज्ञं वावसः सतत् तदहन् अहं तस्मा एव नमस्कृत्य सदः नमस्कृत्येति नमः कृत्य सदः प्रसर्पति सर्पत्यात्मनः आत्मनो नार्त्यै अनार्त्यै नमः नमो रुद्राय मखघ्ने नमस्कृत्य मखघ्न इति मखघ्ने नमस्कृत्या नमस्कृत्येति नमः कृत्या मा पाहि पाहीति इत्याग्नेध्रम् आग्नेध्रं तस्मै आग्नेध्रमित्याग्नेध्रम् तस्मा एव नमस्कृत्य सदः नमस्कृत्येति नमः कृत्य सदः प्रसर्पति सर्पत्यात्मनः आत्मनो नार्त्यै अनार्त्यै नमः नम इन्द्राय मखघ्ने इन्द्रियम्। मखघ्न इति मखघ्ने इन्द्रियम् मे वीर्यम् मानिः निर्वधीः वधीरिति इति होत्रीयम् होत्रीयमाशिषम् आशिषमेव आशिषमित्याशिषम् एवैताम् एतामा आशास्ते शास्त इन्द्रियस्य वीर्यस्य निर्घाताय अनिर्घाताय याः अनिर्घातायेत्यनिः घाताय या वै देवताः सदसि सदस्यार्तिम् आर्तिमार्पयन्ति आर्पयन्ति यः आर्पयन्तीत्या अर्पयन्ति यस्ताः ता विद्वान् विद्वान् प्रसर्पति न प्रसर्पतीति प्रसर्पति न सदसि सदस्यार्तिम् आर्तिमा आर्च्छति ऋच्छति नमः नमोऽग्नये अग्नये मखघ्ने मखघ्न इति मखघ्ने इत्याह आहैताः एता वै देवताः सदसि सदस्यार्तिम् आर्तिमा आर्पयन्ति अर्पयन्ति ताः तायः य एवं विद्वान् प्रसर्पति न प्रसर्पतीति प्रसर्पति न सदसि सदस्यार्तिम् आर्तिमा आर्च्छति ऋच्छति दृढे स्थः दृढे इति दृढे स्थः शिथिरे समीची शिथिरे इति शिथिरे समीची समीची इति समीची मा गुंहसः अगुंहसस्पातम् पातगुं सूर्यः सूर्यो मा देवः देवो दिव्यात् दिव्यादगुंहसः अगुंहसस्पातु पातु वायुः वायुरन्तरिक्षात् अन्तरिक्षादग्निः अग्निः पृथिव्याः यमः यमः पितृभ्यः सरस्वती पितृभ्य इति पितृभ्यः सरस्वती मनुष्येभ्यः मनुष्येभ्यो देवी देवी द्वारौ देवी इति देवी द्वारौ मा संताप्तम् ताप्तम् नमः नमः सदसे सदसे नमः नमः सदसः सदसस्पतये पतये नमः नमः सखीनां सखीनां पुरोगाणां चक्षुषे पुरोगाणामिति पुरः ज्ञानां चक्षुषे नमः नमो दिवे दिवे नमः नमः पृथिव्यै पृथिव्या अहे अहे दैधिषव्य दैधिषव्योत् उदतः अतस्तिष्ठ तिष्ठान्यस्य अन्यस्य सदने सदने सीद सीदयः योऽस्मात् अस्मात् पाकतरः पाकतर उत् पाकतर इति पाकतरः उन्निवतः निवत उत्। निवत इति निवतः उद्वतः उद्वतश्च उद्वत इत्युद्वतः च केशम् केशम् पातम् पातम् मा द्यावा पृथिवी अद्य द्यावा पृथिवी इति द्यावा पृथिवी अद्याह्नः अह्नः सदः सदो वै वै प्रसर्पन्तम् पितरः प्रसर्पन्तमिति प्रसर्पन्तम् पितरो नो प्रसर्पति सर्पन्ति ते एनम् एनमीश्वराः ईश्वरा हिगुंसितोः सदः सदः प्रसृप्य दक्षिणार्धम् प्रसृप्येति प्रसृप्य दक्षिणार्धम् परा दक्षिणार्धमिति दक्षिणार्धम् परेक्षेता ईक्षेता आगन्त अगन्त पितरः पितरः पितृमान् पितृमानहम् पितृमानिति पितृमान् अहं युष्माभिर्भूयासम् भूयासकं सुप्रजसः सुप्रजसो मया सुप्रजस इति सुप्रजसः मया यूयं भूयास्त भूयास्तेति इति तेभ्यः तेभ्य एव नमस्कृत्य सदः नमस्कृत्येति नमः कृत्य सदः प्रसर्पति सर्पत्यात्मनः आत्मनो नार्त्यै अनार्त्या इत्यनार्त्यै भक्षा एहि मा आविश विश दीर्घायुत्वाय दीर्घायुत्वाय शन्तनुत्वाय दीर्घायुत्वायेति दीर्घायुत्वाय शन्तनुत्वाय रायः शन्तनुत्वायेति शन्तनुत्वाय रायस्पोषाय पोषाय वर्चसे वर्चसे सुप्रजास्त्वाय सुप्रजास्त्वाय सुप्रजास्त्वायेति सुप्रजास्त्वाय एहि इहि वसो वसो पुरो वसो वसो इति वसो पुरो वसो प्रियः पुरो वसो इति पुरः वसो प्रियो मे हृदः हृदोऽसि अस्यश्विनोः अश्विनोस्त्वा त्वा बाहुभ्यागुं सख्यासम् बाहुभ्यामिति बाहुभ्याम् सख्यासम् नृचक्षसम् नृचक्षसम् त्वा नृचक्षसमिति नृचक्षसम् त्वा देव देव सोम सोम सुचक्षाः सुचक्षा अव सुचक्षा इति सुचक्षाः अवक्षेषम् खेशम् मन्द्रा मन्द्राभिभूतिः अभिभूतिः केतुः अभिभूतिरित्यभिभूतिः हेतुर्यज्ञानां यज्ञानां वाग्युषाणा युषाणा सोमस्य सोमस्य तृप्यतो तृप्यतु मन्द्रा मन्द्रा स्वर्वाची स्वर्वाच्यदितिः स्वर्वाचीति सु अर्वाची अदितिरनाहतशीर्ष्णी अनाहतशीर्ष्णी वाक् अनाहतशीर्ष्णीत्यनाहतशीर्ष्णी वाग्युषाणा युषाणा सोमस्य। सोमस्य तृप्यतु तृप्यत्वा एहि इहि विश्वजर्षणे शम्भोः विश्वजर्षण इति विश्वजर्षणे शम्भोर्मयो भूः शम्भोरिति शम्भोः मयो भूः स्वस्ति मयो भूरिति मयः भूः स्वस्ति मा हरिवर्ण हरिवर्णेति हरिवर्ण प्रचर चर क्रत्वे क्रत्वे दक्षाय दक्षाय रायः रायस्पोषाय पोषाय सुवीरतायै सुवीरतायै मा सुवीरताया इति सुवीरतायै मा राजन् राजन् विबीभिषः विभिषो मा मे हार्दि हार्दि त्विषा त्विषावधीः वधीरिति वधीः वृषणे शुष्माय शुष्मायायुषे आयुषे वर्चसे वर्चस इति वर्चसे वसुमद्गणस्य सोम वसुमद्गणस्येति वसुमद् गणस्य सोमदेव देवते ते मतिविदः प्रातः सवनस्य मतिविद इति मतिविदः प्रातः सवनस्य गायत्र छन्दसः प्रातः सवनस्येति प्रातः सवनस्य गायत्र छन्दस इन्द्रपीतस्य गायत्र छन्दस इति गायत्र छन्दसः इन्द्रपीतस्य मधुराजकंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य न राजगुंसपीतस्य पितृपीतस्य न राशगुंसपीतस्येति न राशगुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामि रुद्रवद्गणस्य सोम रुद्रवद्गणस्येति रुद्रवद्गणस्य सोमदेव देवते ते मतिविदो माध्यन्दिनस्य मतिविद इति मतिविदः माध्यन्दिनस्य सवनस्य सवनस्य त्रिष्टुप्छन्दसः त्रिष्टुप्छन्दस इन्द्रपीतस्य त्रिष्टुप्छन्दस इति त्रिष्टुप्छन्दसः इन्द्रपीतस्य न राशगुंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य न राशगुंसपीतस्य पितृपीतस्य न राशगुंसपीतस्येति न राशगुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयाम्यादित्यवद्गणस्य आदित्यवद्गणस्य सोम आदित्यवद्गणस्येत्यादित्यवद् गणस्य सोमदेव देवते ते मतिविदस्तृतीयस्य मतिविद इति मतिविदः तृतीयस्य सवनस्य सवनस्य जगती छन्दसः जगती छन्दस इन्द्रपीतस्य जगती छन्दस इति जगती छन्दसः इन्द्रपीतस्य न राशगुंसपीतस्य इन्द्रपीतस्येतीन्द्रपीतस्य न राशगुंसपीतस्य पितृपीतस्य न न राशगुंसपीतस्येति न राशगुंसपीतस्य पितृपीतस्य मधुमतः पितृपीतस्येति पितृपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि। आप्यायस्व प्यायस्वसाम् समेतु एतु ते विश्वतः विश्वतः सोम सोम वृष्णियम् वृष्णियमिति वृष्णियम् भवा वाजस्य वाजस्य संगथे संगथ इति संगथे हिन्व मे गात्रा गात्रा हरिवः हरिवो गणान् हरिव इति हरिवः गणान् मे मा वितीदृशः कीदृश इति तीदृशः शिवो मे सप्तऋषीन् सप्तऋषीनुप सप्तऋषीनिति सप्त ऋषीन् उपतिष्ठस्व तिष्ठस्व मा मे अवाङ्नाभिम् नाभिमति अतिगाः गा इति गाः अपाभ सोमम् सोमममृताः अमृता अभूम अभूमादर्श्म अदर्श्म ज्योतिः ज्योतिरविदाम अविदाम देवान् देवानिति देवान् किमस्मान् अस्मान् कृणवत् कृणवदरातिः अरातिः किम् किमो उधूर्तिः धूर्तिरमृत अमृतमर्त्यस्य मर्त्यस्येति मर्त्यस्य यन्मे आत्मनः आत्मनो मिन्दा मिन्दाभूत् अभूदग्निः अग्निस्तत् तत्पुनः पुनरा आहाः आहार्जातवेदाः जातवेदा विचर्षणिः जातवेदा इति जाता वेदाः विचर्षणिरिति विचर्षणिः पुनरग्निः अग्निश्चक्षुः चक्षुरदात् अदात् पुनः पुनरिन्द्रः इन्द्रो बृहस्पतिः बृहस्पतिरिति बृहस्पतिः पुनर्मे मे अश्विना अश्विना युवम् युवम् चक्षुः चक्षुरा आधत्तम् धत्तमक्ष्योः अक्ष्योरित्यक्ष्योः इष्टयजुषस्ते इष्टयजुष इतीष्टयजुषः ते देवा देव सोम सोमस्तुतस्तोमस्य स्तुतस्तोमस्य शस्तोऽर्थस्य स्तुतस्तोमस्येति स्तुतस्तोमस्य शस्तोऽर्थस्य हरिवतः शस्तोऽर्थस्येति शस्त उक्थस्य हरिवत इन्द्रपीतस्य हरिवत इति हरिवतः इन्द्रपीतस्य मधुमतः इन्द्रपीतस्येतीन्द्रपीतस्य मधुमत उपहूतस्य मधुमत इति मधुमतः उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि। आपूर्याः आपूर्या इत्या पूर्याः स्था आमा मा पूरयत पूरयत प्रजया। प्रजया च प्रजयेति प्रजया च धनेन धनेन च चेति च एतत्ते ते तत तत ये च त्वां त्वामनु अन्वेतत् एतत्ते ते पितामह पितामह प्रपितामह प्रपितामह ये प्रपितामहेति प्रपितामह ये च त्वां त्वामनु अन्वत्र अत्र पितरः पितरो यथा भागं मन्दध्वं यथा भागमिति यथा भागं मन्दध्वं नमः नमो वः वः पितरः पितरो रसाय रसाय नमः नमो वः वः पितरः पितरः शुष्माय शुष्माय नमः नमो वः वः पितरः पितरो जीवाय जीवाय नमः नमो वः वः पितरः पितरः स्वधायै स्वधाया नमः स्वधाया इति स्वधायै श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्।